नमामि दुर्गा ब्रह्मा अब्रह्मा प्रकृति पुरुषरूपां विश्वरूपां सद्सद्स्वरूपां त्रिगुणात्मिकां च जगत्प्रसूताम् अजानजाम् आनन्दनानन्दविज्ञानविज्ञान पञ्चीयपञ्चीकृत पञ्चभूतां जगत्स्वरूपां वेद वेद विद्या विद्यारूपां नमामि। ब्रह्मा महेन्द्र विष्णु शक्ति परमात्मा शक्ति ज्ञान स्वरूपं वागादिरूपां कालस्वरूपां मुक्ति तथा मुक्तिदात्री विजयनीं नमाम्यनन्तां शुद्धां शरण्यां कल्याणदात्री दुर्गा शिवाम् अज्ञेयनन्तां लक्ष्यां जयकां नायक परमश्रेष्ठ मन्त्रमातृकाम् नमामि दुर्गां तां दुर्गा मां समस्त पापनिवारणिश्च भजामि भवभीत भवतारिणिश्च तां चिन्मयातीतां शून्यसाक्षिणीम्। प्रातः